నమస్కారి సాదు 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 నమో తస్స බුද්ධ
प्रतिकार लबन नदी का दिहा नदी त्राही मिला नुकुल रोचन रुचिका गंगानी यन आयतानंद बुद्धादि रत्न त्रयान भाव बलें आयुरारोग्य सपसि दरी दिगा श्री सरसी चिरजीवने वेवा साम्या प्रार्थना मधुर पत्रेवा सतरीर्यव वेमनि वो विभागे सलसेवा किया शिंशन पवत्रनातर अनंत गुणैति तथागत बुदुपियानन वहंसेत मे उदार पूजावन अनंत नवारहादि बुदुगुण समुधायतद स्वासुद्धासक धर्मस्कन्धेतद विमुक्तायतन शीर्षयंतद सर्वज्ञताज्ञाने परिवार कोटैति सीलु ज्ञानधातुंतद बोधिमण्डले दक्वा पुरावदाल सत्किस बोधिपाक्षिक धर्म्यंतद सिथिं सिता निमकल महति अशिरिमन्तो धर्मकाय रूपकाय सम्पत्येतद मागे सिथिं कलिं वचने අනුකුඩා පරමාණු දක්වාම ශ්‍රී ශක්‍ර නාම හරණයාගේම නමස්කාරයෙන් යුතුව පූජා කරමි පූජා වේවා කියන දෙසී නැතිව බුද්ධ පූජා පවත්වමු සාදු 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 නමෝ තස්ස භගවතු අරහතෝ සම්මා සම්බුද්දස්ස නමෝ තස්ස භගවතු අරහතෝ සම්මා සම්බුද්දස්ස නමෝ තස්ස භගවතු අරහතෝ සම්මා සම්බුද්දස්ස ओ कलितो दोषो
संगो उजुपटिपन्नो भगवतो सावक संगो न्यायपटिपन्नो भगवतो सावक संगो सामीचिपटिपन्नो भगवतो सावक संगो यदिदं चत्तारि पुरिसयुगानि अट्ट पुरिसपुग्गलायेस भगवतो सावक संगो बाहुनेयो बाहुनेयो दक्षिणेयो अञ्जलि करणीयो अनुत्तरं पुण्यक्षेत्रं लोकस्सार्थे संगं जीवित पर्यङ्गं शरणं गच्छामि ये च संगा एका च ये च संगा नागता पच्युपन्ना च ये संगा अहं वन्दामि सर्वदा न किमे शरणम् अन्यं संगो मे शरणम् परम् एतेन सत्यवाक्येन भोतु मे जय मङ्गलम् उत्तमङ्गेन वन्देऽहं संगं च त्रिविधोत्तमं संगेयो कमितो दोषो संगो कमतु धम्ममं साधु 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 नमामि बुद्धं गुणसागरं सत्ता सदा हन्तु सुखी अवेलाकायो जिभुज्यो सकलो दुगन्धो गच्छन्ति सभ्ये मरणं अहं च नमामि धम्मं सुगतेन देशितं सत्ता सदा हन्तु सुखी अवेलाकायो जिभुज्यो सकलो दुगन्धो गच्छन्ति सभ्ये मरणं अहं च नमामि धम्मं सुगतेन देशितं सत्ता सदा हन्तु सुखी अवेलाकायो जिभुज्यो सकलो दुगन्धो गच्छन्ति सभ्ये मरणं अहं च नमामि संगं मुनिराज सावकं सत्ता सदा हन्तु सुखी अवेलाकायो जिभुज्यो सकलो दुगन्धो गच्छन्ति सभ्ये मरणं अहं च साधु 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 दुःखे ज्ञानं बुद्धज्ञानं दुःखसमुदये ज्ञानं बुद्धज्ञानं दुःखनिरोधे ज्ञानं बुद्धज्ञानं दुःखनिरोधगामिनि प्रतिपदाय ज्ञानं बुद्धज्ञानं अर्थपरिसंविदे ज्ञानं बुद्धज्ञानं धर्मपरिसंविदे ज्ञानं बुद्धज्ञानं निरुक्तिपरिसंविदे ज्ञानं बुद्धज्ञानं पटिपानपटिसंविदे ज्ञानं बुद्धज्ञानं इन्द्रियपरो परिरक्ते ज्ञानं बुद्धज्ञानं सत्तानं आशयानुशये ज्ञानं बुद्धज्ञानं यमुतपाटिहारे ज्ञानं बुद्धज्ञानं महाकरुणासमापत्त्या ज्ञानं बुद्धज्ञानं सब्बन्युतज्ञानं बुद्धज्ञानं अनावरणज्ञानं बुद्धज्ञानं तीमेहि त्रुदश बुद्धज्ञानेहि समन्नागतं सम्मा सम्बुद्धं भगवन्तं शिरसा नमामि साधु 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 वन्दामि चेत्यं सर्वं सप्तकाले सुपदीक्षितं शारीरिकधातु महाबोधिं बुद्धरूपं सकलं सदा मह्यङ्गलं नागदीपं कल्याणं पदलाञ्चनं दिवाभुवं दीघवापि चेत्यं च मुतिङ्गनं दिशमहाविहारं च बोधिं मरिषवट्टियं स्वर्णमाली महाचेतियं तूपाराम भयागिरिं जेतवनं शेलचेतियं कथाकाचरगामकम् एते षोडशतानानि अहं वन्दामि सर्वदा सैं स्वयस्मिन् सुगतश्च धातूनि मायरं सुज्जलबुद्धरूप स्वर्णमालीति पतितनामं वन्दामहं तूपभरं महङ्गं यन्नं मदाय नदिया पुलिने च तीरे यं सच्च भद्रगिरिते सुमना चलज्ञेयं तत्तयो नकपुरे मुनिनो च पादं तं पादलाञ्चनमहं शिरसा नमामि साधु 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 एकादा
रसपुरे एका नागपुरे अहो एका गंगार विषय एका सिपुन सिंहले चतस्वता महादाता निबान रसदीपिता पूजिता नर देवेहि तापि वंदा धातु योलोकेकनाथ वदनं भुजराज हंस वेनेय्य को मुदवनं वलिशीतलं मीयतिन्दुकार वर रूप विराजमानं वंदामि साधु ममलं जिनदंत धातुं साधु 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 यस मूले निसिन्नोर सभारि विजयं अकापत्तो सर्वं युतं सत्ता वन्देतं बोधिपादपङ्गिमे एते महाबोधि लोकनाथेन पूजिताहमपि ते नमस्सामि बोधिराजा नमस्सु ते पटमं बोधिफलकं द्वितीयं च अनिमिषं तृतीयं चङ्कमनं सिद्धं चतुर्थं रत्नागरं पञ्चमं अजपालं च मुचलिन्देन चट्टमं सप्तमं राजायतनं वन्देतं मुनिसेवितं महाकरुणारसपतिमन्वितस्य अनन्तज्ञानस्य असाधारण पञ्चस्य दश पारमिता बल समुदितस्य दश बल समन्नागतस्य अपरिमेय गुणसागरस्य अम्नाकं सत्तुनो सरस रंसिजाल परिपिन्नं सम्मा संबुद्ध पूजितं श्रीबोधिराजं शिरसा नमामि वन्न पत्त श्वेत कंद भासुरं सत्तु नेत्र पंकजागि पूजितक सातदं अग बोधि नाम वाम देव रुक सन्निपं तं विशाल बोधि पाद नमामि सप्तदा सुप्रकीर्तित रक्तानुराग पुरे समदीक्षित दक्षिण साक भवं सुदमेघवानंबर मेघनिभं जय बोधिमहं प्रणमामि वरं महादयो महासत्तो बोधिमूले निषिद्य पञ्चमारे पराजित्वा पत्तो संबोधिमुत्तमं एतेन सत्यवाक्येन होतु मे जय मङ्गलं महाकारुणिको नाथो हिताय सर्वपालिनं पूरयित्वा पारमी सर्वापत्तो संबोधिमुत्तमं एतेन सत्यवाक्येन होतु मे जय मङ्गलं साधु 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 नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य करणीयमत कुशलेन यन्तं सङ्गं पदं न विसमेच्च सप्पो जोज सुजोज स्वचो समुद्वनति मामि संतुष्टोच सुभरोच अप्रकीचोच सर्लोकोत्ति संत्रिन्द्रियोच निपकोच अप्रभो कुलेषु अनुगित्यो न च कुन्तं समाचरे किञ्चेन विज्ञो परे उपवदेयं सुखिनो वा केमिनो हन्तु सभ्ये सत्ता भवन्तु सुखितत्राये केचिपानभूतस्थितसा वातावरा शेषादिका वाये महन्ता वा मध्यमा रसपानुकतुरादिता वाये वा दिक्ता ये च दूरे वसन्ति अपि दूरे भूता वा सम्भवेशी सभ्ये सत्ता भवन्तु सुखितत्ता न परोपरन्निकुभ्येत नातिमन्येत कद्दचिनं कञ्चि व्यालोचना पटिकसंज्ञा ज्ञान्यमन्यस्य दुःखमिच्चैव माता यथा नियं पुत्रम् आयुषा एकपुत्रमनुरक्षेवं सर्वभूतेषु मान सम्भावये अपरिमाणं मित्तं च सर्वलोकस्मिन् मान सम्भावये अपरिमाणं बुद्धं मदो
सपत्तं तिट्ठं चलन् निसिन्नो वा सयानो वा यावतस्स विगतमिन्द्रो एतं सतिं अभिधेय ब्रह्ममेतं विहारं इदमाहो दिट्टिं च अनुपगम्य सीलवा दर्शनेन सम्पन्नो कामेषु विनेय केदं न हि जातु गर्भशय्यं पुनरेतीति एतेन सज्ज वज्जेन अन्तराया शेषतो माराधयो विनसन्तु जय सिद्धि भवन्तु मे यानि दभूतानि समागतानि बुम्मानि वायानि वान्तलिके सप्येव भूता सुमना भवन्तु अतोऽपि सप्तच्च सुनन्तु भासितं तस्मानि भूतानि सामेत सव्ये मित्तं करोत मानुष्यापजाय दिवाचरत्तो च हरन्त्ये बले तस्मानि मे रक्तत अप्रमत्तायं किञ्चिवित्तं इदवाहुरं मा सर्गेषु वायं रतनं पनीतं ननो समन्नत्ति तथागतेन इदं विबुद्धे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु अयं विरागं नमतं पनीतं यदज्जगा सत्यमुनि समाहितो न तेन धम्मेन समर्थि किञ्चिदं विधम्मे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु यं बुद्धयं विरागं नमतं पनीतं यदज्जगा सत्यमुनि समाहितो न तेन धम्मेन समर्थि किञ्चिदं विधम्मे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु यं बुद्धसिद्धो परिवर्णये शुचिं समाधिमानन्तरिकन्यमाहु समाधिना तेन समो न विद्यति धम्मे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु ये पुङ्गरा अट्टशतं प्रसत्ता चत्तारि एतानि युगानि कुन्ति ते दक्षिणेया सुगतस्य सावका एतेषु दिनानि महापराणि रम्भि सङ्गे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु ये युक्ता मनसा दल्हेन निकामिनो गोतम शासनं हि ते पत्यपत्तामतं विगैह लब्धा मुदा विभूतिं गुञ्जमाना इदं वि सङ्गे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु यतिन्द्रकीरो पटविंसितोऽसिया चतुर्ग्रीवा देवी असम्पतं प्रियो ततोपमां सत्पुरिशं वदामि यो अरियसच्चानि अवेक्ष्य पश्यति इदं वि सङ्गे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु ये अरियसच्चानि विभावयन्ति गम्भीरपन्येन सुदेशितानि किञ्चापि ते हन्ति भुसप्रमत्ता न ते भवन्नट्टमङ्गाधियन्ति इदं वि सङ्गे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु सहावसदर्शन सम्पदाय अयसुधम्म जरिता भवन्ति सक्काय दिव्यविचिकित्सितं च शीलव्रतं वापि यदर्थि किञ्चि चतुः पाये च विप्रमुत्रो चापि कानामि अभवो कातुमिदं वि सङ्गे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु किञ्चापि शोकं मं करोति पापकं कायेन वाचा उदचेत सा वा अभवो सोदस पटिच्छादाय अभद्रतादित्यपदस्य उत्थायितं वि सङ्गे रतनं पनीतं एतेन सच्चेन सुवर्ति होतु वनप्रगुह्ये यथा पुष्यतग्ने गिम्मानमासे पटमस्मिन् गिम्मे ततोपमं ब्रह्म वरं न देशै निर्वाणगामिं परमं हिताय
संभव विरक्त चित्ताय टिके भवस्मि एकीन बीजा विरुल्लित चंदा निपंति आयतायं प्रदीपो इदम्पि संगे रतनं वनीतम् एतेन सच्चेन सुवर्ति होतु यानि भूतानि समागतानि गुम्मानि वायानि वरंकरिके तथागतं देव मनुष्य पूजिता बुद्धं नमस्साम सुवर्ति होतु यानि भूतानि समागतानि गुम्मानि वायानि वरंकरिके तथागतं देव मनुष्य पूजिता धर्मं नमस्साम सुवर्ति होतु यानि भूतानि समागतानि गुम्मानि वायानि वरंकरिके तथागतं देव मनुष्य पूजिता संगं नमस्साम सुवर्ति होतु एकेन सज्जवर्येण दुःखावुपशमिन्तुमेतेन सज्जवर्येण भयावुपशमिन्तुमेतेन सज्जवर्येण रोगावुपशमिन्तुमे अपेतयन्द्रकुमारेकराज हरिषवर्णो पटविश्वभासो तं नमस्सामि हरिषवर्णं पटविश्वभासं भयाच्च गुप्ता विनरे मुरत्तिं ये ब्राह्मणा वेदभूसब्दं मे ते मे नमो ते च मां पालयन्तु नमस्तु बुद्धानं नमस्तु बोधिया नमो विमुक्तान नमो विमुक्तियायुमं सोपरित्तं कत्वा मूलो वासं कप्लयेति एतेन सत्यवर्थेन अन्तरायासेषतो मारादयो विनाशन्तु जय सिद्धि भवन्तु मे विरूपकेलिने मित्तं मित्तं ये राहदेहि मे चव्यापुत्रेहि मे मित्तं मित्तं कन्ना गोतमकेहि च अपादकेहि मे मित्तं मित्तं द्विपादकेहि मे चतुःप्रदेहि मे मित्तं मित्तं बहुप्रदेहि मे मामं अपादको हिंसि मामं हिंसि द्विपादको मामं चतुःपदो हिंसि मामं हिंसि बहुपदो सव्ये सत्ता सव्ये पाना सव्ये भूता च केवला सव्ये भद्राणि पश्यन्तु मा कञ्चि पापमा अपमानो बुद्धो अपमानो धर्मो अपमानो सङ्गो अपमानवन्तानि श्रींसपानि हरिविज्यका शतपदि उन्नानाभि सर्वभूमूषिका कथा मे रक्का कथा मे परित्ता पटिक्रमन्तु भूतानि सोऽहं नमो भगवतो नमो सत्तन्नं सम्मा सम्बुद्धानं पीयेतेन सज्जवर्येण अन्तरायासेषतो मारादयो विनश्यन्तु जय सिद्धि भवन्तु मे विपशिष नमतो जप्कुवन्तस श्रीमतो सिगिस्सपि नमतो सप्तभूतानुकम्पिनो वेशभुस्स नमतो नमातकास तपस्विनो नमतु कपुसन्दस्स मारसेनापमतिनो कोणागमनस्स नमतु ब्राह्मणस्स उषीमतो कस्सपस्स नमतु विप्रमुत्तस्स सभदीयाङ्गे असस्स नमतु सत्यपुत्रस्स श्रीमतो नमो ते संसत्तन्नं सम्मा सम्बुद्धानं पीयेतेन सत्यवर्येण अन्तरायासेषतो मारादयो विनश्यन्तु जय सिद्धि भवन्तु मे साधु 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 इदं वो ज्ञातीनं होतु सुखिता हन्तु ज्ञातयो इदं वो ज्ञातीनं होतु सुखिता हन्तु ज्ञातयो इदं वो ज्ञातीनं होतु सुखिता हन्तु ज्ञातयो आकाशकाचुम्मट्टा देवानागा महिदिका पुण्यन्तम् अनुमोदित्वा चिरं रक्षन्तु शासनम् आकाशकाच बुम्मट्टा देवानागा महिदिका पुण्यन्तम् अनुमोदित्वा चिरं रक्षन्तु देशनम् आकाशकाच बुम्मट्टा देवानागा महिदिका पुण्यन्तम् अनुमोदित्वा चिरं रक्षन्तु मम परम् अस्मिन् विहारे च आरामे
देवता अनुमोदित्वा इमं पुण्यं रक्षन्तु दीनशासनं भुज्यं सुमतं फलं कप्लशतसहस्राणि षोडशानि असंख्ये सांबरं बोधिसंभारे आगतो जाति जातिषु नियतो बुद्ध भावाय भद्रप्राप्ये इदंति मे बोधिसत्तो च मेत्ययो पुण्यं मे अनुमोदतो मामे बाल समागमो सतन समागमो होतु याव निपानपत्तिया पायेन वाचा चित्तेन प्रमादेन मया कथम अक्षयं कमनिबन्ते भूरिपन्य तथागत कायेन वाचा चित्तेन प्रमादेन मया कथम अक्षयं कमनि सन्न सन्दित्तिका कालिक कायेन वाचा चित्तेन प्रमादेन मया कथम अक्षयं कमनि संग पुण्याकेत अनुत साधु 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 श्रद्धावीं गौरवीं नुवनीं कर्म फल विश्वासीं අද විසින් අප රැස්ගත් කරගත් අත්පත් කරගත් පූර්ණණය කරගත් දියුණු කරගත් කුසලානි සංසබඳය අහස පුරා සිටින දෙවියෝ දිවා විතරවන් සැප බල ප්‍රඥා යස ඓශ්වර්යෙන් වැඩෙත්වා දෙවියන්ගේ දෙහැන් ගැටවරණ සියලු මනුෂ ප්‍රජා වෙතත් ලෝ වෙතත් සැනසේවා දෙවියෝද ප්‍රාර්ථනීය බෝධි නමා මහ නිවනින් සැනසෙත්වා හිතරිත මැදියා සියලු සත්‍යෝ සුඛී සුවපත් භාවයට පත් වේවා උදෑසන දවල් දාන සන්ධ්‍යා බුද්ධ වන්දනාදී පූජා ද්‍රව්‍ය සලබනා සපයන සමට මේ කැපකරු දරුවන්ටත් මේ අති භයංකාර කාලය තුළ මේ කැපවීමෙන් මේ කටයුතු කරන මේ දරුවන් සෑම දෙනාටත් ඔවුන් හැදූ වැඩූ මෞද මෞපියන්ටත් අමා මහ නිවන දක්වාම සැනසිල්ල වේවා දායක මණ්ඩලයටත් නිවෙස් සිට සජීවීව බුද්ධ වන්දනා කුසලයේ සිද්ධ කරන මෞපිය දූ දරුවාදී ලංකා වාසී සමටත් ලෝක වාසී සමටත් ගරු පූජනීය ස්වාමීන් වහන්සේලාටත් ඒකාන්තයෙන් සතර ඉරියව්වේම සැනසිල්ල වේවා ආර්ගාරෝග්‍ය සම්පත් සිද්ධ වේවා අසනීප කර්තල දුක් අඳුරු භාගක සියල්ල දුරු වේවා නොලැබූ සැප සම්පත් අබත්වා වැඩූ සම්පත් වැඩි දියුණු වේවා ආර්ගාරෝග්‍ය සැප සිද්ධ වී සම්‍යක් අභිමතාර්ථයන් සිතුම් නිර්වණයකින් භද්‍රගතයකින් කල්පවෘක්ෂයකින් චින්තා මානිකයකින් පූර්ණ චන්ද්‍රමන් දේශයේ උල්පතකින් මතු පැලන්නාසේ මුදුන්පත් වේවා සියලු සත්‍යව අනන්ත බුද්ධානුභාවයෙන් සමකල්හිම සතර ඉරියව්වේම වෛර නැත්තෝ වෙත්වා තරහ නැත්තෝ වෙත්වා දුප්පීඩා නැත්තෝ වෙත්වා නිදුක් වෙත්වා නිරෝගී වෙත්වා පරම සෝපස් ස්වභාවය වන අමා මහ නිවනින් සැනසෙත්වා කියලා අපි මෛත්‍රීන් ආශිංසන පවත්වනවා අභිවාදන සීලස නිච්ඡං වද්ධා වචායිනෝ චත්තාරෝ ධම්මා වද්දන් ආයුවන්නෝ සුඛං බලං ආයුරෝග්‍ය සම්පatti සර්ව සම්පatti මේවච දෝ නිබ්බාන සම්පatti මිනාතේ සමිජ්ජතු